એક નાના બાળકે શરૂઆતમાં માનવ એનું નામ, વેર ઇઝ હી? આઈ અગેન વોન્ટ ટુ હેવ અ બિગ એપ્લોઝ ફોર હિમ. ધેર ઇઝ. એના મુખેથી ધાણી ફૂટે એમ વાત ફૂટતી હતી. તમે તમારા બાળકોને આ સંસ્કાર કેમ ના આપી શકો? Give him the best of education which this land provides. એની ના નથી. वक्रतुंड महाकाय सूर्यकोटि समप्रभा Bring the one more. निरविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा लंबोदरं नमस्तुभ्यं सततं मोदकप्रियः निरविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. नारद उवाच प्रणम्य शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन् नित्यम् आयुकामात् सिद्धये. प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यं यः पठेन्नर न च विघ्नं भयं तस्य सर्वसिद्धिकरं लभो. विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं. जपेत गणपति स्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशये. अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पये तस्य विद्या भवेत् सर्व गणेशस्य प्रसादतः.